अथ सप्तश्लोके दुर्गा। शिव उवाच। देवी त्वं भक्तसुलभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थम् उपायं ब्रूहि यत्नतः। देवी उवाच। शृणु देव प्रवक्ष्यामि कलौ सर्वेष्ठसाधनं मया तवैव स्नेहेनाप्यं वास्तुतिः प्रकाश्यते। ॐ अस्य श्रीदुर्गासप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः, अनुष्टुप् छन्दः, श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः, श्रीदुर्गा प्रीति।